अभीतानैवासि प्रकटितवराभीतविनया दयात्रातुं दातुं फलमपि च वाञ्छा समधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वामाराध्या प्रणतजनसौभाग्यजननी पुराणानि भूत्वा पुररिपुमविशोभमानयत् स्वरोऽपि त्वां नत्वा रतिनयनलेखेन वपुषा मुनीनामप्यन्तः प्रभवति मोहाय महताम् तरुपोषं मौली मधुकरमयी पञ्चविसिका वसन्तः सामन्तो मलयमरुदायोदनरतः तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अवाङ्गाते लब्ध्वा जगदिदमनन्तो विजयते तणत्वा श्रीराम कलिकलवकुम्भस्तननता परीक्षीणा मध्ये परिणतशरच्चन्द्रवदना धनुर्बाणान् वासं सुनिमविदधाना करतलैः पुरस्तादास्ताम्नः पुरवरिदुराहो पुरुषिका सुरासिन्धोर्मध्ये सुरविटपिवाटी परिवृते मणिद्वीपे दीपो मणिगृहे शिवाकारे मञ्चे परमशिवपर्यन्तनिलयां भजन्ति त्वां धन्याः प्रतिचरचिरानन्दलहरी महीमूलाधारे तमपि मणिपूरे भूतवहं स्थितं स्वादिष्ठाये हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपतं सहस्रारे पद्मे सहरहसि पत्या विकलसे सुराधारसारैः चरणयुगलान्तर्विकलितैः प्रपञ्चं सिञ्चन्ति उदरविरसानाय मनसा अवाप्य स्वां भूमिं भुजगविपमध्युष्टवलयं स्वमात्मानं कृत्वा स्वविशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रतिज्ञाभिः शम्भो नवविरविमूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाशत्रिवलया त्रिवेदाभिः सार्धं तव शरणकोणापरिणता त्वदीयं सौन्दर्यं तुहिनैकण्ठे तुलयितुं कवीन्द्राकल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौत्सुक्यात् अमरललना यान्ति मनसा तपोभिर्दुष्टावान् गिरिगिरिससायुज्य पदवी नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुरावन्ति शतसः कलद्वेणीबन्धाः कुजकलसमिस्रस्तसिजयाः हठात्प्रत्यक्कान्त्यो विरलितरूपरायुधयः हितोषत्पञ्चाशत् द्विसमधिकपञ्चाशदुदके उदासे द्वाषष्टि चतुरधिकपञ्चाशदलिले
शरीराविर्भागिल् सिदधति सतां रञ्जनमणि सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वसिन्याद्या विश्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमला मोदमधुरैः तनुच्छायाभिस्ते तरुणधरणि श्रीशरणिभिः दिवं सर्वापूर्वी अरुणिमणिमग्ना स्वरजयः भवन्त्यस्य मनहरिणशालीननयना समोघस्य गदिगदिनगीर्वाणगणिका मुखं बिन्दुं कृत्वा कुशयुगमदस्तस्य ददतो अराधं ध्यायेद्यो परमनिशिते मन्मथकलां ससच्चः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्यासु रमयति रवीन्द्रस्तनयुगां किरन्तीमङ्गेभ्यः किरणयुगं वादरसं हृदित्वा मादत्ते हिमकरशिलामूर्तिविमयः ससर्पाणां दर्पं शमयति शकुन्ताधिपैव जलप्लुष्टां दृष्ट्या सुखयति सुधाधारसिनया नलिल्लेका तन्वीं कपटशशि वैश्वानरमयीं षण्णां मयूरगणितपदानां तवकलां महावद्वाटव्यां हृदिकमलमायेन मनसा महान्तः पश्यन्तो ददति परमाह्लादलहरीं भवानि त्वं दासे मयि विदधदृष्टिं सकरुणां इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि सायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदां त्वया हृत्या वामं बहुरवैरुप्येन मनसा शरीरार्थं शम्भो रवणमपि सख्ये हृदमभूत् यदेतद्रूपं सकलमरुणाभं त्रिनयनं उदाभ्यामानम्रं कुटिलशशि चूडालमकुटम् जगत्सूते दाता हरिहरिरुद्रक्षपयते तिरस्कुर्वन्नेतत् स्वमपि मधुरी संस्थिरयति सदा पूर्वः सर्वं चलितमनुगृह्णाति रसिका सवाद्यामालम्ब्य क्षणचलितयोरुचलितयोः प्रयाणां देवानां त्रिगुणजनितानां तपसिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तदानि त्वत्पादो वहनमणिपीठस्य निकटे स्थितार्गे ते सेस्मन् पूरितरोत्तं समकुटा विरञ्चिं पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनम् विदन्त्री माहेन्द्री विगतिरपि संवीयतंसा महासंहारेऽस्मिन् विहरति सति तत्परिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिप्रादक्षिण्या भ्रमणमसनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्या पर्याय सर्वभवतु
यज्ञे विलसितम् सुधामप्यस्वाद्य प्रतिभयजरा मृत्युहरिणी विपद्यन्ते विश्वे इति सतमताः कराळं यक्ष्मेयं कवलितवतः कालकलना न शम्भोस्तन्मूलं तव जननिनाटङ्कमहिमा किरीटं वैरिञ्चं हरिहरपुरकैटवविदः कठोरे कोटीरे सलसिजनिजं भारिमकुटम् प्रणम्रे श्वेतेषु प्रसवमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते सदेहोद्भूताभिर्ऋणिभिरणिमार्गाभिरभितः निषेव्ये नित्ये त्वाम् आमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयन समृद्धिं हृदयः महासंवर्ताग्निः विजयति वीराजनविधिं चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनं स्थितस्तत्सिद्धि प्रसवपरतन्त्रैः वसुपतिः पुनस्कन्निर्बन्धात् अखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं चिरतरमवाचीदरनिदम् शिवशक्तिकामः शिशिरधरविसीतकिरणः स्वरोहं सस्यग्रहणपराहरयः अमीहुल्लेखाभिः तिस्रुभिरवताभिष्फटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम् स्वरं योनिं लक्ष्मीं हृदयमितमादौ तव मनो निरायैके नित्ये निरवधि महाबोधरसिका भजन्ति त्वां चिन्तामणिगुणनिबद्धा च वलया शिवाग्नौ जुग्मन्तः शरीरं त्वं शम्भो शशिविरक्षोरुहयुगं तवात्मानं मन्ये भगवति तवात्मानमनघम् अतशेषशेषी द्वयमुभयसाधारणतया स्थितः सम्बन्धो मां समरसफलानन्दहरयो मरस्त्वं योनत्वं मरुदसि मरुत्सारनिरसि महापुरस्त्वं भूमिः त्वयैवरिरगायां नहि परम् त्वमेव स्वात्मानं परिणमयितुं विश्वंशा चिदानन्दाकारं शिवयुवति भावेरयुक्ते तवाजाग्रस्तं तवनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमलितवासं करशिला यमाराध्यं भक्त्या रविशसि सुखीनामविषये निरालोके लोके निवसति हिमालोककुवरे विशुद्धौ ते शुद्धस्फटिकनिर्मलं योगगणकं शिवं सेवे देवी अतिशिवसमानव्यवसितां ययोकाञ्चायान्त्याः शशिकिरणदारुभ्यशरणे विभूतान्तर्कान्ता विलसति चकोरीव जगति सम्मीलः संवित्तमहारमकरतिलैकरसिकं हरेहं सद्बन्धं किमपि महता मानसचरम् यदा रागादश्चारदपुरितविद्या परिणतिः यदा लक्ष्ये दोषात् गुणमखिलमद्वयमयैव तव स्वादिष्ठाने उदवहमधिष्ठाय निरतं तमीळ
संवर्तं जननि महतीं तान्द्रसमयां यदा लोके लोकान् दहति महती क्रोधकलिते दयात्राया दृष्टिः शिशिरमुपचारं रजयति तटिस्पन्दं शक्त्या दिव्यहरिपन्थि स्मरणया स्मरन्नारत्नाभरणपरिणतिधनुषं तवस्याहं मेघं तमभिमणिपूरैकशरणं निषेवे वर्षं तं हरविनिरतप्तं त्रिभुवनं तवाधारे मूले सहसमयया दास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उपाड्यामेताभ्यां मुदयमुद्दिश्य दयया सनाताभ्यां गर्भे जनकजननीमार्जगदितं गदैर्माणिक्यत्वं गगनमणिभिः सान्द्रकटिलं किरीटं ते हैमं विमलीसुते कीर्तयति यः सनीले यक्षाया चरणशकलं चन्द्रशकलं गरुसौम्यासीरं कीर्तननिबद्धानिर्जनं दुनोदुत्थान्तं नः दुरितदलितेन्दीवरवनं कलस्निग्धस्रक्ष्णं चिगुरनिकुरुम्भं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धं सुमनसो वसन्त्यस्मिन् मन्ये बलमदनवाढी विलपिनां तनोतु क्षेमं नः तव वदनसौन्दर्यलहरी वरीवाहस्तोत्र शरणिर्वसीमन्तशरणिः वहन्ती सिन्दूरं प्रबलकवली भारतिविरा ऋषां वृन्दैर्वन्दी सुरमिवरवीनाथकिरणं हराणैः स्वाभाव्या जयकलवसतीविरलकैः हरितं ते वक्त्रं परिहसति पङ्केरुहरुचिं तरस्मेरे यस्मिन् रचनरुचिकिञ्जल्करुचिरे सुगन्धो माद्यन्ति स्मरदहनचक्षुर्मधुरिहः ललाटं लावण्यं शुचिविमलमावादिलवय गहीयं तन्मन्ये मकुटघटितं चन्द्रशकलं विपर्यासन्न्यासात् उभयमपि सम्पूय शमितः सदारे पस्योतिः परिणमतिराकाभिमकरः रोगुत्मेदिञ्चे भुवनभयभङ्गव्यसनिः त्वदीये नेत्राभ्यां मधुकररुचिभ्यां हृदरत्नम् तनुन्मन्ये सव्ये यणकणगृहीतां रतिपते प्रकोशे मुष्टाचा स्थगयति विगूढालतटे आसूते सव्यं तव नयनमत्तात्मकतया प्रिया मां वामन्ते सुजति रजनीनायकतया हृदया ते दृष्टिः करजयितहेमामृतरुचिः समादत्ते सन्ध्यां दिवसनिचयोरन्तरचरी विशाला कल्याणी स्फुटगचिरयोध्राकुवलैः कृपाधाराधारा किमपि मधुरा मोदपतिका अहन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं दत्तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भा तवकमकरन्दैकरसिकं कटाक्षाक्षेप भ्रमरकलमौ कर्णयुगलम् अमुञ्चं तौ दृष्ट्वा तव नवरसा स्वादतरणौ असूया
शयनं किञ्चिदरुणं शिवे शृङ्गारार्थ तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिसचरिते विस्मयवती हराहिर्यो गीता सरसिरुह सौभाग्यजननी सतीषु स्नेहाते मयि जननि दृष्टिः सकरुणा हृदे कन्नाभ्यन्नं वरुदैव पक्ष्माणि ददति पुरा मे तु स्निग्धव्रतसहस्रविद्रावणकले इमे नेत्रे गोत्र गणपति कुलोत्तं सकलिके तवाकर्णा कृष्ण स्मरसरविलासं कलयतः विभक्तत्रैवर्ण्यं यशिगलितनीलाञ्जनतया विभातित्वन्नेत्र हृदयमिदमीशानदयिते पुनः सृष्टुं देवा रुहिणहरिपुत्रामरतां रजसत्वं विभ्रतमणिग्रहाणां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रैरेत्रैः अरुणधवलश्यामरुचिभिः तदस्रोणो गङ्गा तपनतनयेति ध्रुवमं प्रयाणां तीर्थानाम् उपनयसि संवेदनवनम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुस्वन्तो धरणिधरराजन्यतनये तदुन्मेषाचारं जगदिदमशेषं प्रलयतः परित्रातुं संगे परिहृतनिमेषास्तवत्सः तवावर्णे कन्ये जगनयन वैशून्यसकिता लीयन्ते तोये नियतमनिमेषासफलिका इयं च स्वीवत्तत्रकप्रकवाणं कुवलयं जहाति प्रत्यूषे विसिच विकटय्यप्रविशति दृशाद्रागी यस्य धरदलितनीलोत्पलञ्चा दयायां संलीनं सवयपयामासिते अनेनायं धन्यो भवति न च ते हानिर्यथा वनेवा हन्येवा समकरनिपातो हिमकरः अराणं ते वाणी विवरमकराजन्यतनये न केशामादत्ते कुसुमसरकोदण्डकुतुकम् तिरश्चीनो यत्र श्रवणमतमुल्लङ्घ्यविलसन् अवाङ्गव्यासङ्गो दिशति सरसन्धानविशनाम् सुरत्कण्डाभोगप्रतिफलितराटङ्कयुगलम् चतुश्चक्रं मन्ये तवमुपविदं मन्मथरथम् यमारूप्य नृत्य यवनिगतवर्तेन्दुचरणम् महावीरो मारः प्रमदपतये सञ्चितवते सरस्वत्या सूक्तिः अमृतलहरी कौसलहरी पिबन्त्या सर्वाणि श्रवणशृङ्गाभ्यामविरलम् चमत्कारस्याघातयितशिरसः कुण्डलरमणो चमत्कारै सारै कलिवचनं समाचष्टैव ते असौ नासावंसः सुगिलगिरिवंसध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहन्त्यन्तर्मुक्ताः शिशिररत्नस्वादगलितं समृद्ध्याय तासां बलिरपि च मुक्तामणिकरः प्रकृत्या रक्ताय सवसुदलितं तच्च दर्शे प्रवक्ष्ये सादृश्यं जनयतु
फलं पितृमलता न बिम्बं तद्बिम्ब प्रतिफलनरागादरुणिमं तुलामध्यारोढुं फलमिव न लज्जेरकलया स्थितज्योत्स्नाजालं तव वदनचन्द्रस्य विवतां चकोराणामासीत् हरिरसतया चञ्चुजडिमाम् अतस्ते सीतांसो अमृतलहरी आम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि कृशं काञ्चिकहिया अविश्रान्तं पच्यु गुणगणकथा भीडयच्छा जपापुष्पच्छाया तव जननि जिह्वाजयसा यदग्रासीनायाः स्फटिकदृशदक्षश्च विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा गणे चित्वा दैत्या नवभृतशिरस्त्रैकवचिभिः विवृत्तैः चण्डांसा त्रिपुरहर निर्माल्य विमुखैः निशाकेन्द्रोपेन्द्रैः शशिविगतकर्पूरशकला विलीयन्ते मातः तव वदनताम्बूलकला विपञ्च गायन्ति विविधमपदानं पशुपते स्वयानत्रे वक्तुं चरितशिरसा साधुवचने तदीयै माधुर्यै लपलपिततन्त्रीकलरवां निजां वीणां वाणी विजुलयति चोळेन निकृतं कराग्रेण स्पृष्टं रुधिरगिरिणा वत्सलतया गिरीशेनोदस्तं कुकुरधरपानाकुलतया करग्राह्यं शम्भोः मुखमुरवृतं गिरिसुते तदङ्कारं ब्रूमकम्यहरितं उदाशेषानित्यं पुररमयितुं कण्टकवती तव ग्रीवादत्ते मुखकमलनालस्त्रियमियं स्वतस्येदाकायावनुबहुरचम्पारमणया रुणानीलारित्यं वहति यततो हारलटिका गले रेखातिस्रो जलितमकगीतैकनिपुणे विवाहव्यानन्दा प्रचुरदुरसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुररागाकरभुवा प्रयाणां ग्रामाणां श्रीयमसीमानयुवते रुणानि रुद्रीणां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिजभवत्सौरिवदनैः नगेभ्यः सन्त्रस्यन् प्रणमदनादन्तिकल्पो चतुर्णां शीर्षाणां सममभयहस्तात् प्रणवीय नगानामुद्युक्
कविसुरा नवीनां प्रौढानाम् अदनिकमनीय कवनिता अरक्रोधायावलिविरवलिवेन वपुषा कबीरे तेनाभि सरसिरुतसन्तो मनसिजः समुद्रस्तो तस्मात् अजलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति यदे तत्कालिन्दी कनकतनद्वारिसे तुझे मध्ये किञ्चित् जननि तव यत्त्वानि सुधियाम् विभक्ता तन्योन्यम् उजकलशयोरन्तरगतम् तनूभूतं योगम् प्रतिसर्वनाभिमुररिणी शिरोगन्धावत्रः स्तनम्बुजरोमावलियतः कलावाणं कुण्डम् कुसुमशरतेजोकृतभुजः प्रदेवीराकारम् इव पितवनाभिर्विरिसुते विलद्वारं सिन्धे विरिसनयनानां विजयते निसर्गक्षीणस्य स्तनतटफलेन क्रमशो तमन्मूर्ते नारी जलकसनकैर्गृह्यतैव चिरन्ते मध्यस्य तुरीयतटिनी धीरतरुणा समावस्थास्तेनो भवतु कुशलं शैलतनये कुतो सद्यस्सिच्च तटकटकपूर्वाकपितुरौ कषन्तो दोर्मूले कनककलशावौ कलयताम् तव प्राणुम्बङ्गात् अलमितिवलग्नं तनुभुवा विधानत्वं देवी त्रिवलिलवलीवल्लिदेवा गुरुत्वं निस्तारं क्षितिधरपति पार्वतीजा इदं वादासीत्य परिहरणरूपे अणिहरे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमती इदं भक्ताधारः स्थगयति लघुत्वं नयेषा कलीन्द्राणां सुन्नान् कनककदली काण्डपटली उमाभ्यामूरुभ्याम् उभयमपि नित्युच्च भवति सुहृत्ताभ्यां पत्युः प्रणतिकटिनाभ्यां गिरिसुते विविघ्ने जानुभ्यां विबुधकलिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते विशङ्गौ जङ्घेते विषमनुसिको ताडमकृता यदग्रे दृश्यन्ते दशसरफला पादयुगली नगाग्रश्चन्मानः सुरमकुटसालैकलिशिलाः श्रीरामूर्धानो धरति तव यौ शेखरतया महाप्येतो मातः शिरसि दयालये चरणौ अयोपाधर्वादः वसुपति जटाजूट
श्रियमणि सृजन्तौ समयिना सरोजं तत्पादौ जननि जयतश्चित्रमिह किम् पदं मे कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा वाणिभ्याम् उपयमनकाले पुरविदा यदाधायन् व्यस्तं वृषतिरयमाणेन मनसा क्रीडां करकमलसङ्कोचचभिः तरुणां असत इव ते चण्डिचरणौ पराणि स्वस्तेभ्यः किसलयनाट्येन ददातां दरिद्रेभ्यो भद्रां श्रियमणि समन्नाय ददतौ राणे दीनेभ्यः श्रियमणि समासात् सदृशी महन्तं सौन्दर्यं करकरमकरन्दं वितिरति तवास्मिन् मन्दारस्तवक सुभगे यातु चरणे निमज्जन्मा जीवः करणचरणश्चरणतां पदन्यासक्रीडा परिजयनिवारभ्रुमनसः सरन्तस्ते केलं पवनकलां सानजहति अतस्तेषां शिक्षां सुभगमणिमञ्जीरणिता जलाराजक्षाणं चरणकमलं चारुचरिते तथास्ते मञ्चत्वं रुहिणहरिवृद्धे सरभृतः शिवस्वच्छाया ललितकपटप्रच्छदपटः त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरशृङ्गारो रसैव दृशां योगिकुलकम् अरागेशेषु प्रकृतिसरला मन्दहसिते शिरीषा वाचित्ते वृषतोपसोहाकुशलरे मृदुसङ्गन्नी मध्ये मृदुरसिकारोहविषये जगत्त्रातुं शम्भो जयति करुणा काचिकरुणा कलङ्कं कस्तूरी रजनि करबिम्बं जलमयं कराभिकर्पूरैः करकतकरण्डं विदितं अतस्त्वद्भोगेन प्रैजिनमिदं रिक्तमुपरं विधिर्भूयो भूयो विविडयति नूनं तव कृते पुरारातेरन्तः प्रभति ततस्त्वच्चरणयो सपर्या मर्यादा करणकरणानामसुलभा तथा कीर्ते नीता शतमकमुखा सिद्धिमतुला तवत्कारो प्रातः विरमरा अलत्रं वैधात्रं कटिकटिभरं तेन कवयः श्रियो देव्या कोपां न भवति पतिकैरपितनैः महादेवं हित्वा तवसति सती नामचरवे भुजाभ्यामासङ्गः पुरवकतरोरप्यसुलभः गिरामाभूर्देवीं रुहिणी आगमविदो हरे पत्नीं पद्मां हरसहचरीं मर्दितनयां दहीयावापित्वं दुरधिगानि सीममहिमा महामाया विश्वं रमयसि परब्रह्ममहिषी कदाकाले मातः कलयमयिकालक्तरसं विधेयं कीर्त्यासि तव चरणनिधेतनजनं प्रकृत्या मूकानाम् अपि च कविता कारणतया कदा नृत्ये वाणी मुखकमलताम्बूलरसतां सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते तदेवादिवर्त्यं श्रीलयति रम्येण वपुषा
चिरञ्जीवन्नेव शब्दवत्पासाभ्यतिकरः परानन्दाभिज्ञम् रसयति रसम्